ॐ श्री श्रीनिवासमहं वन्दे मौनिहृत्पद्मभास्करं ज्ञानानन्दप्रदातारं ध्यानगम्यं परात्परम् शङ्कापङ्कविनिर्मुक्तं साधुसत्पुरुषावनं सङ्कटापहरं देवं वेङ्कटेशं नमाम्यहम् सुखशान्तिप्रदातारं सर्वानर्थनिवारकं सच्चिदानन्दरूपं श्रीवेङ्कटेशं नमाम्यहम् सुखार्थी तत्सुखं याति सुखी याति महासुखं यत्कृपातो ह्यहं वन्दे वेङ्कटेशं निरन्तरम् आसेतु शीतनगरी लोको काङ्क्षति दर्शनं नमामि तं वेङ्कटेशं कलिप्रध्वंसिनं सदा सुविख्यातोऽस्ति यो ह्यत्र कलौ वेङ्कटनायकस्दिव्यप्रभाभासितं तं वेङ्कटेशं नमाम्यहम् अव्ययानन्ददातारं दिव्यशक्तिप्रदायकं श्रीनिवासाख्यं तेजः वेङ्कटेशं नमाम्यहम् माता मे ह्यलमेल्मङ्गा पिता वेङ्कटनायकः भ्रातरो मे मित्रसभक्तास्त्रिलोके मद्गृहं ध्रुवम् श्रीनिवासाष्टकामिदं यः पठेच्छ्रद्धया धिया सुखशान्तिसमृद्धिभ्यां सर्वदा सम्प्रमोद